वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतम् समस्तदेवकवचं सर्वदेवशिखामणिः। इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्यसंशयः। ऐश्वर्यं राजसन्मानं भक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनम्।